श्री गुरुभ्यो नमः। नमः सर्वेभ्यः। अहमस्मि चंद्रमोहन। अद्य अहम् अत्र ससन्धि द्वादश भाव साधनं प्रदर्शयामि। यथा वयं जानीमः, जातक निर्माणार्थे प्रथम लग्नं पूर्वे वयं साधितवन्तः, दशम लग्नम् अपि साधितवन्तः। इतः परं किं भवति, प्रथम लग्ने षट् राशि योजयामः चेत् सप्तम लग्नं प्राप्यते। पुनः दशम लग्ने षट् राशि योजयामः चेत् चतुर्थ लग्नं भवति। इतः परं कार्यं भवति ससन्धि द्वादश भाव साधनम्। अन्य प्रकारः अपि अस्ति। अहं तु चतुर्थ भावं स्वीकृत्य एवं प्रथम भावः द्वयोः स्वीकृत्य कार्यं कुर्मः। चतुर्थ भाव चतुर्थ भावे प्रथम भावः शोधयामश्चेत् फलम् आगच्छति, अन्तर्फलम्। एतत् फलं पुनः षड्तः भागाहारं कुर्मः चेत् षष्ठांशः लब्धिरूपेण प्राप्यते। एतत् षष्ठांशः अस्ति, एतस्य अग्रे कार्यं भवति। इदानीम् अत्र विजातीय अस्ति। भवति अत्र अस्ति राशि अंश कला विकला, किन्तु भागाहारः कुर्मः चेत् एतस्य कृते सजातिः करणीयं। कथं करणीयम्? अत्र अस्माकं पार्श्वे राशि अस्ति, राशिः 30 अंशात्मक भवति। तो गुणाकारः कुर्मः 30तः। पुनः यः अस्माकं पार्श्वे अंशात्मकमानम् अस्ति योजयामः चेत् अंशात्मकमानं प्राप्यते। किन्तु कलारूपेण अपि अस्ति, पुनः कला परिवर्तनं करणीयं। कला षष्टितः भागाहारः, यः कला अस्ति यः योजयामः चेत् कलात्मकमानं। पुनः विकला अपि अस्ति, विकलात्मक षष्टितः पुनः भागाहार गुणाकारः कुर्मः। एवं 30 विकला अपि योजयामः चेत् अस्माकं पार्श्वे विकलात्मकमानम् अत्र प्राप्यते। इदानीं भागाहारः कर्तुं शक्यते। भागाहारः कुर्मः चेत् षष्ठांशः प्राप्यते। कथम्? अत्र अस्ति, षट्तः भागाहारः कुर्मः चेत् 52035 टाइम गच्छति, अवशिष्यते 0। एतत् अस्माकं पार्श्वे विकलात्मक आगच्छति, किन्तु अस्माकम् अभीष्टं तु अग्रे अस्ति। पुनः षष्टितः भागाहारः कुर्मः चेत् कलात्मकमानम् आगच्छति और विकलारूपेण अस्माकं पार्श्वे लब्धि अस्ति। एतत् अत्रैव स्थापनीयं। विकला वयं प्राप्तवन्तः अत्र। पुनः अंशात्मकमानम् अपेक्षते। अंशात्मकमानं पुनः षष्टितः भागाहारः कुर्मः चेत् अंशात्मकमानं प्राप्यते। चतुर्दशवारं गच्छति, अवशिष्यमानम् अस्ति यः कलात्मकरूपेण अस्माकं पार्श्वे आगच्छति, अंशात्मकरूपेण अत्र फलम् आगच्छति। इदानीम् अस्माकं षष्ठांशः सिद्धं भवति। एतत् षष्ठांशस्य कार्यं भवति प्रथमतः चतुर्थ भावपर्यन्तम्। अत्र एतत् गणितं तु चतुर्थतः सप्तम पर्यन्तम् आवश्यकं भवति, अग्रे करणीयं। किन्तु अहम् अत्रैव कृतवान्। किम् इत्युक्ते एकस्मिन् पार्श्वे सर्वे भवेयुः। अत्र एकराशितः अथवा 30 अंशतः यः षष्ठांशः विशोधयामश्चेत् अस्माकं पार्श्वे शेषांशः अवशिष्यते। एतस्य कार्यम् अग्रे भवति। अतः अस्माकं पार्श्वे प्रथमलब्धिरूपेण अस्ति षष्ठांशः, द्वितीयलब्धिरूपेण अस्ति शेषांशः। द्वयोः कार्यः अग्रे भवति। इदानीम् अग्रिम कार्यम् अस्ति प्रथमलग्न प्लस षष्ठांशः। यदि हम प्रथमलग्ने षष्ठांशः योजयामश्चेत् अस्माकं प्रथमभावसन्धिः आगच्छति। अत्र प्रथमभावसन्धौ पुनः षष्ठांशः योजयामः चेत् द्वितीयभावः स्वयमेव आगच्छति। एतत् द्वितीयभावः। पुनः षष्ठांशः योजयामश्चेत् द्वितीयभावसन्धिः भवति। अस्मिन् सन्धौ पुनः षष्ठांशः योजयामश्चेत् तृतीयभावः स्वयमेव आगच्छति। पुनः एतदेव कार्यं
षष्ठांशः योजयामश्चेत् तृतीयभावे तृतीयभावसन्धिः अपि आगच्छति। अस्मिन् सन्धौ पुनः षष्ठांशः योजयामश्चेत् तत् चतुर्थभावम् आगच्छति, यावत् पर्यन्तं षष्ठांशस्य कार्यं भवति। अत्र चतुर्थभावः षड्राशि चतुर्विंशति अंशः अष्टकला एवं द्विचत्वारिंशत् विकलारूपेण अस्ति। अत्र पश्यामश्चेत् चतुर्थभावः सेम् एज इट इज अस्ति। अतः वयं वक्तुं शक्नुमः एतत् गणितं सम्यक् अस्ति। इतः परं द्वितीयकार्यं भवति अत्र शेषांशस्य कार्यं। पुनः चतुर्थभावः यः अस्ति अत्र शेषांशः योजयामश्चेत् भवति अत्र चतुर्थभावः सन्धि आगच्छति। पुनः शेषांशः, अत्र षष्ठांशः लिखितं मया, शेषांशः अस्ति। पुनः शेषांशः योजयामश्चेत् पञ्चमभावः, पञ्चमभावे पुनः पञ्चमभावसन्धि, पञ्चमभावसन्धौ पुनः योजयामश्चेत् षष्ठभावः आगच्छति, एवं षष्ठभावसन्धिः अपि आगच्छति। पुनः योजयामश्चेत् अत्र सप्तमभावः प्राप्यते। सप्तमभावः पुनः उपरि पश्यामः, नवराशि 27 अंश, 25 कला एवं 12 विकला, अत्र सेम् अस्ति। अतः एतत् गणितम् अपि सम्यक् एव अस्ति, एतत् ज्ञातुं शक्यते। पुनः अग्रिमकार्यं भवति, अस्माकं पार्श्वे एतत् वयं साधितवन्तः। प्रथमभावसन्धि, द्वितीयभावसन्धि, तृतीयभावसन्धि, चतुर्थभावसन्धि, षष्ठभावः प्लस् सन्धि, यावत् पर्यन्तं वयं साधितवन्तः। अग्रे कार्यं भवति, अत्र षट्राशियोजनेन प्रत्येकस्मिन् भावे एवं भावसन्धौ षड्राशि योजयामश्चेत् स्वयम् एव अग्रिमभावः आगच्छति, ससन्धि। अत्र अस्माकं चतुर्थस्फुटाः ये सन्ति, लग्नस्फुटाः, अत्र पश्यामश्चेत् सम्यक् एव अस्ति। एवमेव प्रकारेण ससन्धि ससन्धि 12 भावसाधनं भवति। इतः परं चलितचक्रं निर्माणं भवति। धन्यवादः।